तत्र नाम्ना विशेषाः प्रामाणिकव्याख्यानं दृष्टं परन्तु सौभाग्यभास्करसदृशं व्याख्यानं तन्नास्ति। अन्यानि व्याख्यानानि सन्ति वा इति मया न ज्ञायते। एतत् व्याख्यानं मया पठितं बहु समीचीनं, बहु समीचीनमस्ति। तत्र उपोद्घातेपि बहवः विषयाः सन्ति आरम्भे तान् अधिकृत्य भास्कराचार्यैः सहस्रनामसु तत्र दृष्टाः बहु व्याकरणविषयाः बहु विवरणं वेदान्तविषयाः व्याकरणविषयाः नवशास्त्रप्रवीणाः भास्कराचार्यः सौभाग्यभास्करमिति अत्यन्तं समीचीनं भास्कररायः कृपया अस्तु। श्रीगुरुभ्यो नमः। नमस्सभायै सभापतिभ्यश्च अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सदात्मनिरतं शान्तं श्रीविद्यामन्त्रविग्रहं नौमि शास्त्रेषु निष्णातं वेङ्कटेश्वरसद्गुरुं। नमस्सभायै सभापतिभ्यश्च अत्रत्यानां सभासदः नमस्कृत्य अस्मद्गुरोः चरणाङ्घ्रिपद्मे प्रणामां च समर्प्य सौभाग्यभास्करम् इति ग्रन्थम् अधिकृत्य कानिचित् विषयानि यथामति वक्तुं प्रयते। श्रीविद्यातन्त्रशास्त्रे प्रस्थानत्रये ग्रन्थाः नित्याषोडशिकार्णवं सौभाग्यभास्करं परिवस्यारहस्यं चेति। तत्र देव्याः रहस्यनामसहस्रकीर्तनस्य रहस्यतर सद्गुरुसम्प्रदायैकवेद्यस्वरूपत्वेन स्वगुरुः श्री नृसिंहानन्दनाथानाम् अनुग्रहेण च श्रीभासुरानन्दनाथः अथवा श्रीभास्कररायः सौभाग्यभास्करं नाम ग्रन्थम् अरचयत्। तत् भास्कर इति नामसादृश्यरीत्या अयं ग्रन्थः 12 प्रकरणेषु विभक्तः अस्ति। यथा आदित्यस्य 12 कलाः किरणाः सन्ति तद्रीत्या एव अयं ग्रन्थोपि 12 कलासु विभक्तः अस्ति। प्रथमः कलायाम् उपोद्घातरूपेण भास्कररायैः व्याख्यानं कृतं। द्वितीयाः कलायाः आरभ्य 11 कलापर्यन्तं श्रीललितासहस्रनामस्य 1000 श्लोकाः 100 श्लोकेषु विभज्य तैः व्याख्यानं कृता। अन्तिमा 12वी कला तु फलश्रुतिः भवति। तत्र प्रथमतः श्रीभास्कररायः 5 श्लोकैः ग्रन्थस्य स्वपरिचयं ग्रन्थस्य उद्देश्यं महत्त्वं च उक्त्वा व्याख्यानं प्रारभते। श्रीगम्भीरविपश्चितः पितुरभूदद्यः कोणमाम्बोदरे विद्याष्टदशकस्य मर्मभिरभूदद्यः श्रीनृसिंहाद्गुरोः यश्च शिवदत्तशुक्लशरणैः पूर्णाभिषिक्तो भवत् सत्रेता त्रिपुरा त्रयीति मनुते नातेव नातत्रयीम् इति प्रथमः श्लोकः। 5 श्लोकः भवति। 5 श्लोकैः स्वपरिचयं ग्रन्थस्य उद्देशं किमर्थमस्य व्याख्यानं करोति इति विवृत्वा तदनन्तरं व्याख्यानस्य प्रारम्भं करोति आचार्यः भास्कराचार्यः। अतः श्लोकः तद्व्याख्यानं गद्यरूपम् उभयमपि तेनैव कृतं। प्रथमः मङ्गलः श्लोकः तु अन्यः तत् श्लोकः सः श्लोकः अस्य गुरुणा कृतः। इदं प्रथमः 5 श्लोकाः तु भास्कररायैः एव कृतमस्ति। तत्र स्वपरिचयं किमर्थं ग्रन्थस्य व्याख्यानं करोति। सः रघुवंशश्लोक परांशुलभ्ये फले लोभात् उद्बाहुरि वामनः इति तस्य असामर्थ्यं च उक्त्वा अति गम्भीरम् अस्ति रहस्यनामस्तोत्रम् इति सः वर्णयति इति।
अथ प्रथमकलासु उपोद्घातरूपेण भास्कररायैः वर्णितमस्ति। तत्र प्रथमे श्लोके सम्प्रदायेन स्वपितरौ गम्भीररायं कोणमाम्बां विद्यागुरुं श्री नृसिंहाचार्यं च नमस्कृत्य श्री शिवदत्तशुक्लगुरुणा पूर्णाभिषेकः कृतः इति उक्त्वा गुरुत्रयं स्वगुरुत्रयं नातत्रयं गुरुत्रयम् आहवनीय गार्गपत्य दाक्षिणात्य त्रेताग्निरिव ऋग्यजुस्सामवेदाः त्रयीमिव साक्षात् जगदम्बां त्रिपुरामिव स गुरुत्वयं नातत्रयं त्रयीमिति मत्वा नमस्करोति, सम्प्रदायेन नमस्करोति श्री बासुरानन्दनाथः। तदनन्तरं श्री गुरुचरणसनातः श्री बासुरानन्दनाथः वीरवृन्दान् अर्थात् पंडितपरिषदान् नमस्कृत्य तेषां प्रीत्यर्थं तेषां प्रीतिकरं च स्वगुरुकृतपरिभाषाम् अनुसृत्य अहम् इदं व्याख्यानं विवृणोमि इति अपि कथयति। वस्तुतः श्री ललितासहस्रनामस्तोत्रं जगदम्बायाः साक्षात् जगदम्बायाः अष्टाभ्यः वाग्देवताभ्यः मुखादेव निःसृता एव इति सर्वे जानन्त्येव। परं एतत् ललितानामसहस्रम् अति गुह्यतरम् अति गम्भीरं तेषाम् अर्थोपि अति गुह्यतरं भवति इति सर्वे जानन्त्येव। परं एते रहस्यनामसहस्रं ब्रह्माणी रमेशी ब्रह्म विष्णु शिवादयः एतासां देवतानामपि तस्य एकस्यापि नामस्य व्याख्यानं कर्तुं न शक्यते इति आचार्याः मन्यन्ते। परं कथम् अहं करिष्ये, एतेषां देवतानामपि एकस्यापि नामस्य व्याख्यानं कर्तुं न शक्यते, परं कथम् अहं शक्नोमि इति सः किञ्चित् विषादयति, विस्मयति च। एतादृशं बृहत् कार्यं कथमहं साधारणः मनुष्यः करोमि इति। किमर्थमिति चेत् सः यद्यपि सः 18 शास्त्रेषु निष्णातः, श्लोके अति विद्याष्टदशकस्य इति पदः अस्ति, सः 18 शास्त्रेषु महापण्डितः निष्णातः आसीत्। यद्यपि सः 18 शास्त्रेषु निष्णातः आसीत् तदापि सः आत्मानं साधारणं मनुष्यं मत्वा कथमहम् एतत् बृहत् कार्यं करोमि इति किञ्चित् चिन्तयति। यत् मादृशः साधारणमनुष्याणां कृते एतादृशं बृहत् कार्यं कथं सम्भवति इति। परन्तु जगदम्बायाः अनुग्रहेण एव कापि वाग्देवता कन्या तस्य गुरुत्रय निर्नेचनजलैः पवित्रीकृतजिह्वायाम् उपविश्य सा वाग्देवता एव अस्य व्याख्यानं करोति इति सः मनुते, सः आचार्येण भास्कराचार्येण सः मनुते। तदनन्तरं सः भास्कररायः प्रार्थयति, आप्राचः ब्रह्मपुत्रनदेन पवित्रीकृतकामाख्या प्रदेशात् आप्रदीची दिशि सिन्धुनद्या पवित्रीकृतगान्धारदेशपर्यन्तं दक्षिणदिशि रामसेतोः आरभ्य उदीची दिशि तुहिनगहनकेदारदेशपर्यन्तं विराजितानां विद्वत्समूहानाम् अर्थात् समग्रं भारतदेशे विराजितानां विद्वत्समूहानाम् अयं मम यत्नः सुखयतु इति प्रार्थयति। अयं मम यत्नः सुखयतु। किमर्थमिति चेत् विद्वानेव जानाति विद्वज्जनपरिश्रमम् इति वाक्यानुसारं समग्रं भारतदेशे विराजितान् विद्वत्तल्लजानां प्रीत्यर्थं सः अयं ग्रन्थकारः बासुरानन्दनाथः अस्य ग्रन्थस्य व्याख्यानं कर्तुं प्रारभते। बासुरानन्दनामः तस्य दीक्षानामः अस्ति, भास्कररायः तस्य व्यवहारनाम अस्ति। एक एव भास्कररायः इति तस्य नाम। तस्य त्रिगुरुः स्वपितरौ विद्यागुरुं दीक्षागुरुं त्रयीमिति मत्वा तेषामपि नमस्कृत्वा एव सः ग्रन्थस्य व्याख्यानं कर्तुं प्रारभते। इह खलु निखिलपुरुषार्थसाधने
निखिलपुरुषार्थ धर्मार्थ कामपुरुषार्थेषु मोक्षप्राप्त्यर्थं श्रवणमनननिधिध्यासन इति साधनान् अतिरिच्य भक्तिः एव अत्यावश्यकी भवति। पूर्वोपि तया उक्तं भक्तिः एव सुलभं मार्गमिति। अतः एतत् प्राप्त्यर्थं ललितासहस्रनाम पारायणं श्रवणं वा सुलभम् उपायं मार्गं भवति इति कारणादेव श्री बासुरानन्दनाथः अस्य व्याख्यानं करोति इति सः मनुते। प्रथमतः सम्प्रदायेन सः पञ्चभिः एतत् सर्वम् उक्त्वा स्वगुरुकृत मङ्गलश्लोकम् अनुसृत्य स्वमङ्गलश्लोकस्य व्याख्यानं कुर्वन् अस्य व्याख्यानस्य प्रारम्भं करोति। प्रथमः स्वगुरुकृत प्रथमः श्लोकः त्रिपुरां कुलनिधिमीडे अरुणश्रियं कामराजविद्याङ्गी त्रिगुणैर्देवैः निनुताम् एकान्तां बिन्दुगां महारम्भाम् इति प्रथमः श्लोकः। त्रिपुरां त्रयात्मकं पुरं भूपुरं मण्डलकोण रेखा मन्त्रादिसमूहो वा यस्याः तां त्रिपुराम् उक्तं कालिकापुराणेषु त्रिकोणं मण्डलं महत् भूपुरं च त्रिरेककं मन्त्रोऽपि त्र्यक्षरः प्रोक्तः मन्त्रोऽपि त्र्यक्षरः प्रोक्तः तथा त्रयं पुनः पुनः त्रिविधा कुण्डली शक्तिः त्रिदेवानां च सृष्टये सर्वे त्रयं त्रयं प्रोक्तं यस्मात् तस्मात् त्रिपुरामता इति त्रिपुरस्य अर्थः भवति। सो मन्त्रोऽपि त्र्यक्षरः भवति। किमर्थमिति चेत् बालामन्त्रोऽपि त्र्यक्षरः भवति। पञ्चदशी मन्त्रेऽपि त्रिकूटः भवति। षोडशी मन्त्रेऽपि त्रिकूटं भवति। सो भूपुरे त्रिरेखा भवति। मण्डलमपि त्रिविधि भवति। अत्र सर्वे त्रयं त्रयं प्रोक्तं यस्मात् तस्मात् त्रिपुरा मता इति तस्य अर्थः भवति। इति चेत् सः त्रिपुरां जगदम्बां ईडे इति अर्थः भवति। तत्तु द्वितीयं पदं त्रिपुरां कुलनिधिं कुलस्य निधिः कुलनिधिः तत्र साजात्यात् कुलं यूतमिति कोशात् तदनन्तरं परमशिवादि स्वगुरुपर्यन्तं वंशो वा कुलं सदाशिवसमारम्भां भगवत्पादमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति श्लोकात्। न आचारो वा कुलं न कुलं कुलमित्याहुः आचारः कुलमुच्यते आचाररहितो राजन् न इह अमुत्र न नन्दति इति भविष्योत्तरपुराणवचनात्। तदनन्तरं सुषुम्ना मार्गो वा कुलम् इति अन्योपि अर्थः भवति। सुषुम्ना मार्गो वा कुलं कथमिति चेत् कुहु पृथिवीतत्त्वं लीयते यस्मिन् तत् आधारचक्रं शक्यसम्बन्धात्। अतः कुलनिधिं कुलस्य निधिः कुलनिधिः त्रिपुरां कुलनिधिं जगदम्बाम् ईडे इत्यर्थो स्पष्टं भवति। त्रिपुरां कुलनिधिं तदनन्तरम् अरुणश्रियम् इति शब्दः भवति। अरुणश्रियम् अरुणा रक्ता श्रीः कान्तिः यस्याः ताम् अरुणश्रियम्। अस्मिन् पदे अरुणवर्णः प्रतिपादितः भवति। जगदम्बायाः वर्णः अरुणवर्णः भवति। ललितापरमेश्वर्याः वर्णः यथा प्रभातसूर्यस्य वर्णः अरुणः भवति तद्रीत्या एव जगदम्बायाः ललितापरमेश्वर्याः वर्णोऽपि अरुणवर्णः भवति। बालात्रिपुरसुन्दर्याः वर्णोऽपि अरुणवर्णः भवति। अरुणकिरणजालैः रचिता सावकाशा विद्युतजपपटीका पुस्तकाभीतिहस्ता इतरकरवराढ्या पुल्लकल्हारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। अस्मिन् श्लोके ध्यानश्लोकेऽपि अरुणवर्णः प्रतिपादितः। तस्मिन् रीत्या एव ललितासहस्रनाम ध्यानश्लोके अरुणां करुणातरङ्गिताक्षीमिति सर्वेपि अरुणवर्णः प्रतिपादितः। अतः
अरुणा रक्ता श्रीः कान्तिः यस्याः ताम् अरुणश्रियं त्रिपुरां कुलनिधिम् अरुणश्रियं जगदम्बां प्रणमामि ईडे इति अर्थो भवति। तदनन्तरं कामराज विद्याङ्गीम् इति पदः भवति। कामराज कामेश्वराख्य परमेश्वरेण विद्धं सामरस्यापन्नम् अंगं यस्याः सा कामेश्वरेण विद्धं सामरस्यापन्नम् अंगं यस्याः ता कामराज विद्याङ्गीम्। अत्र अर्धनारीश्वर स्वरूपः अथवा कामेश्वर कामेश्वरी ऐक्यस्वरूपः प्रतिपादितः भवति। अर्थात् त्रिपुरां कुलनिधिम् अरुणश्रियं कामेश्वर विद्याङ्गी जगदम्बा ईडे। तदनन्तरं त्रिगुणैः देवैः निनुतां त्रिभिः गुणैः सत्व रज तमोमयैः गुणैः अथवा ब्रह्म विष्णु रुद्रैः नितरां नुतां स्तुताम् इत्यर्थः। किमर्थमिति चेत् जगदम्बा एव सर्वेषाम् आधारभूता पराशक्तिः भवति। तथा तद्रीत्या तस्मात् कारणादेव ब्रह्मविष्णुरुद्रैः अपि सा सततम् आराधिता भवति इति कारणेन त्रिभिः गुणैः देवैः नितरां नुतां स्तुताम् इति कारणादेव त्रिपुरां कुलनिधिम् अरुणश्रियं कामराजविद्याङ्गीं त्रिगुणैर्देवैः निनुतां जगदम्बाम् ईडे। तदनन्तरम् एकान्ताम् इति एकः पदः अत्र अस्ति। एकान्ताम् एको रहो देवतां मुख्यां प्रसिद्धां अम्बां प्रणमामि इत्यर्थः। एकान्तां किमर्थमिति चेत् इदमेव उक्तं किल जगदम्बा एव सर्वासां सृष्टीनाम् आधारभूता भवति। सा एव पराशक्तिः परब्रह्मस्वरूपिणी इति कारणादेव सा अनुपमा, तस्य उपमा नास्ति, लोके तस्य उपमा कापि नास्ति इति कारणादेव सा एकान्ता मुख्या प्रसिद्धा अपि कथिता भवति। अस्य पदस्य अन्योपि विशेषः अर्थः भवति। एकान्ताम् एकान्ताम् अत्र अकारः च असौ इकारः शिवकामसुन्दरीं वा अकारः ब्रह्मविष्णु रुद्र ब्रह्मविष्णु ईशकमटेषु इति विश्वकोशात् अर्थात् अकारः शिवस्वरूपः इकारः कामः मन्मथः प्रोक्तः इति कारणात् अकार इकार आद्गुणादिति सूत्रेण एकारः भवति। सो अकार शिव इकार काम सुकान्तां येः कान्तां शिवकामसुन्दरी इति अर्थोपि अत्र भवति। अत्र त्रिपुरां कुलनिधिम् अरुणश्रियं कामराजविद्याङ्गीं त्रिगुणैः देवैः निनुतां एकान्ताम् अम्बां जगदम्बाम् ईडे। तदनन्तरं बिन्दुगाम् इति पदः भवति। बिन्दुगाम् अत्र अम्बायाः स्थानं श्रीचक्रे अम्बायाः स्थानं बिन्दुस्थानमेव भवति। तत्र बिन्दु सर्वानन्दमयचक्रं गच्छति इति कारणात् सा जगदम्बा ललितापरमेश्वरी सदैव बिन्दुस्थाने एव निवसति। बिन्दुस्थानं गच्छति इति कारणात् बिन्दुगां बिन्दुं गच्छति इति सा बिन्दुगां प्रणमामि नौमि नौमि इति कारणादेव तत्र बिन्दुगाम् इति शब्दप्रयोगः भवति। अन्तिमा शब्दात् महारम्भां महाब्रह्माण्डादिरूपो वा यस्याः ताम् ईडे इति अर्थः भवति। त्रिपुरां कुलनिधिम् अरुणश्रियं कामराजविद्याङ्गीं त्रिगुणैर्देवैः निनुताम् एकान्तां बिन्दुगां महारम्भां जगदम्बाम् ईडे प्रणमामि इति अस्य श्लोकस्य व्याख्यानं करोति बासुरानन्दाचार्यः। तदनन्तरं चलनसूत्रमाध्यमेन कटपयादिसंख्यमार्गेण एकस्यापि नामः अपि नाम प्रतिपादित नामोद्धारः अपि ग्रन्थे प्रदर्श्यते। ललितासहस्रनामस्य वैशिष्ट्यं किमिति चेत् ललितासहस्रनामे किमपि नाम द्वित्वं न भवति, द्विवारं न आगच्छति, द्विरुक्तं न आगच्छति। सर्वे सहस्रं नामानि पृथक् पृथक् नामानि एव सन्ति इति ललितासहस्रनामस्य विष्णुसहस्रनामे आगच्छति, परन्तु ललितासहस्रनामे किञ्च एकमपि नाम
द्विवारं न आगच्छति इति अस्य ग्रन्थस्य वैशिष्ट्यम् अस्य बासुरानन्दनाथेन कटपयादिसूत्रं चलनसूत्रमाध्यमेन नामोद्धारमपि प्रदर्श्यते ग्रन्थेन तद् अन्यपि विस्तारेण अन्यस्मिन् अवकाशसमये उक्त्वा एतदुक्त्वा विरमामि धन्यवादः एतावान् प्रवाहः संस्कृतभाषायां मया दृश्यते कुत्रापि विच्छेदः नैव कर्तव्यः इति चिन्तितं मया कियत् समयः स्वीक्रियते स्वीक्रियताम् 40 निमेषात्मकः प्रवाहरूपेण कुत्रापि स्थगनं